ॐ श्री परमात्मने नमः। ॐ श्री कृष्णाय नमः। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। सर्वेभ्यो नमो नमः। जयतु संस्कृतं, जयतु मनुकुलं। मम नाम आनन्दकुमारः। अहं संस्कृतभारती तेलंगाणायाः कार्यकर्ता अस्मि। वयं सर्वे जानीमः यत् अस्मिन् मासस्य 15 दिनाङ्कात् आरभ्य अग्रिममासस्य 15 दिनाङ्कं यावत् ब्रह्मश्री नरेन्द्र काप्रे वर्यस्य अध्यक्षत्वे भगवद्गीताम् अधिकृत्य संस्कृतभारती तेलंगाणया आयोजिते मासात्मिके गीताध्ययने वर्गे भवतां सर्वेषां संस्कृतविदुषां संस्कृत अनुरागिणां च स्वागतम् अस्ति। इदानीं दीपप्रज्वालनं कृत्वा अस्य कार्यक्रमस्य शुभारम्भं कुर्मः। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नीतिभिः सीद सादनम्। ॐ श्रीमहागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। ॐ श्रीमहासरस्वत्यै नमः। अस्तु, इदानीं ध्येयमन्त्रस्य पठनं कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। अस्तु, अस्यां श्रीमद्भगवद्गीता व्याख्यानमालायां पंडिताः संस्कृतज्ञाः एकैकम् अध्यायं स्वीकृत्य व्याख्यानं कुर्वन्तः सन्ति। अस्तु, अस्माकम् अद्यतने दिने अस्माकं सौभाग्यवशात् अमरेन्द्रवर्यः व्याख्यानं करोति। सः किञ्चित् विलम्बेन प्रविशति। तस्मिन् पर्यन्तम् अहं व्याख्यानं करोमि। व्याख्यानं करोतु इति अस्माकं गुरुना नरेन्द्र काप्रे वर्येण सूचना अस्ति, आज्ञा अस्ति। अस्तु, व्याख्यानात् पूर्वं 17 श्लोकपठनं चिरञ्जीवी प्रत्यूषा महोदये करोति। अस्तु, प्रत्यूषा महोदये। अस्तु, नमस्कारः सर्वेभ्यः। नमस्कारः। अस्तु, अत्र एका सूचना अपि अस्ति महोदय। अस्माकं संस्कृतभारत्याः कार्यालये
గీతాపారాయణ కార్యక్రమం ప్రచలన్ అస్తి ఇదానీం. ఇప్పుడు అక్కడ కార్యక్రమం నడుస్తోంది. మహోదయ. అందుకని ఇక్కడ అది కూడా చూపించడం వాళ్ళు లాగిన్ చేశారు ఈ జూమ్ లోకి. తే సర్వే తత్ర కుర్వంతి. వయం అస్మాకం వ్యాఖ్యానమాలాయాం అగ్రే నిగామః इति सूचना अस्ति. अस्तु, प्रत्यूषा महोदय कृपया आरम्भं करोतु. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ सप्तदशोऽध्यायः. अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः. श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु. सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत. श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः. यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः. अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः. दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः. मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्. आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु. आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः तस्या स्निग्धा स्थिरा हृद्या आहाराः सात्विकप्रियाः. कट्वं ललवणात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदाः. यातयामङ्गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्. अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः. अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्. विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते. देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते. अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते. मनःप्रसाद सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते. श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षभिर्युक्तैः सात्विकं परिचक्ष्यते. सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवं. मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं. दातव्यमिति यद्दानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं. यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम्. अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम्. ओम तत्सदिति निर्देशो ब्राह्मणस्त्रिविधः स्मृतः. ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुराः तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां. तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः. सद्भावे साधुभावे च सदित्ये तत्र युज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते. यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदद्धीयं सदित्येवाभिधीयते. अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्यनो इह. ओम तत्सदिति श्रीमद्भगवद्गीतासु
उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्यायः। ओम श्रीकृष्णार्पणमस्तु। योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं। श्रीकृष्णं वन्दे जगद्गुरुं। जय श्रीकृष्ण। गुरुभ्यो नमः। धन्यवादः। अत्युत्तममस्ति। धन्यवादाः महोदये। भवत्याः पुत्रः अपि रोदनं करोति इति अहं शृणोमि। अस्तु, धन्यवादः। चिन्ता धन्यवादः। अस्तु, सर्वेभ्यो नमो नमः। अहम् अस्माकं व्याख्यानस्य आरम्भं करोमि। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। गुरुरेव गति गुरुमेव भजे गुरुणैव सहस्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। अस्तु, अस्माकं गुरुना नरेन्द्र काप्रे वर्येण प्रोत्साहितोऽस्मि। अत्र गतमासस्य 15 दिनाङ्कात् प्रथमोऽध्यायस्य भगवद्गीतायाः प्रथमोऽध्यायस्य आरम्भतः ह्यस्तने दिने यत् षोडशोऽध्यायस्य व्याख्यानम् अभवत्, व्याख्यातारः सर्वे हनुमत्सदृशाः महानुभावाः पंडिताः। तेषाम् अपेक्षया तेषां पुरतः मम व्याख्यानं तु मर्कटनृत्यम् इव भवति इत्यहं मन्ये। अहं संस्कृतमपि भगवद्गीता अपि किञ्चिदेव जानामि, किन्तु भक्त्या श्रद्धया यथाशक्ति यथा मतिः सप्तदशोऽध्यायस्य व्याख्यानं कर्तुं प्रयत्नं करोमि, उद्युक्तः अस्मि। अस्तु, अत्र प्रप्रथमं तु मम परिचयं तु अहमेव करोमि। अत्र मम परिचयम् इत्युक्ते मम भगवद्गीता प्रयाणस्य परिचयम्, एवं मम संस्कृत अध्ययनस्य परिचयम् इति वदामि। अत्र मम संस्कृत प्रयाणगुरुः मम धर्मपत्नी एव। मम धर्मपत्नी कारणात् एव अहं संस्कृतपठनं कृतवान्, भगवद्गीतायाः पठनमपि कृतवान्। अत्र भगवद्गीता मध्ये किमस्ति, विषयद्वयमेव अस्ति। प्रथमं तु ज्ञानमार्गं, द्वितीयं तु कर्ममार्गम्। अस्माकं जनानां प्रति ज्ञानमार्गं तु असाध्यं, कर्ममार्गमेव अवशिष्टम्। अत्र कर्म एव कर्तव्यम् इति मम मनसि अभिप्रायः अस्ति। किन्तु अत्र मम किञ्चित्
भगवद्गीता सम्पूर्णभगवद्गीतायाः पठनं करणीयम् इति किञ्चित् आलोचना, किञ्चित् भावना अहं प्राप्तवान्। तथा अहं संस्कृतमाध्यमे शङ्करभाष्यं, ब्रह्मश्री पुल्लेल श्रीरामचन्द्रवर्यस्य तेलुगु अनुवादः, स्वामिनः सुन्दरचैतन्यानन्दस्य तेलुगुभाष्यमपि अहं सम्पूर्णतया एकमेकं पदं पठितवान् इति वक्तुं शक्नोमि। तदा अहं मम ज्ञानं किञ्चित् मम ज्ञानं किञ्चित् प्राप्तवान् आसीत्। अत्र जीवनस्य दीपिका इति भगवद्गीता। अत्र जीवनस्य दीपिका इत्युक्ते वयं वदामः यूजर् मैन्युअल् इति। वयं तत्र जन्म प्राप्त्यनन्तरं किं कर्तव्यं, कथं कर्तव्यं, कथं प्रवर्तनं कर्तव्यं, कथं भोजनं खादनीयं, सर्वं तत्र भगवद्गीता मध्ये अस्ति। अत्र यूजर् मैन्युअल् इति वयम् अवश्यम् उपयोगं कुर्मः इति। अत्र साङ्केतिकशब्दानाम् अर्थं मुख्यं वा उत अनुसरणं मुख्यं वा इति मम मनसि सर्वेषाम् अस्ति। अत्र साङ्केतिकशब्दानि इत्युक्ते कर्म, मनस्, चित्तम् इत्यादि विषयाणां ज्ञानम् आवश्यकं वा इति मम मनसि सर्वेषाम् अत्र अस्ति। किन्तु अनुसरणं भगवद्गीतायां यत् श्रीकृष्ण परमात्मा बोधयति, तस्य विषयस्य अनुसरणं वयं न कुर्मः चेत् साङ्केतिकशब्दानाम् अर्थं ज्ञातुं किं लाभम् इति मम मनसि किञ्चित् चिन्तनमस्ति। अत्र वयं पश्यामः चेत् गीता, सम्पूर्णगीता तु प्रश्नोत्तरकालांशः इति। अत्र कुरुक्षेत्रे भगवान् अर्जुनः तत्र गतः, तत्र किं भवति, प्रश्नः समाधानम् इति एव तत्र भवति। अत्र अन्यत् विषयमपि मम मनसि आगच्छति। श्रीकृष्ण परमात्मा अत्युत्तम गुरुः। अत्युत्तम गुरून् वयं प्राप्स्यामः चेत् अत्युत्तमतया समाधानमपि प्राप्तुं शक्नुमः। अत्र पश्यामः चेत् अर्जुनः तु धीरः, शूरः, ज्ञानी, शिवस्य प्रति युद्धं कृत्वा पाशुपतास्त्रं प्राप्तवान्। किन्तु प्रथमाध्याये किं भवति, अत्र कुरुक्षेत्रे गत्वा पितामहं, गुरुं, तदनन्तरं बन्धून् सर्वान् पश्यति। दृष्ट्वा किं भवति, तस्य ममकारस्य अभिवृद्धिः भवति। तस्य तमोगुणम् इत्युक्ते अहं किमपि न करोमि, अहं किमपि न कर्तुं शक्नोमि, मया किमपि न कर्तव्यम् इत्यादि मनो चित्तवृत्ति यत् भवति तदेव तामसगुणम् इति। अर्जुनः प्रथमाध्याये अर्जुन विषादयोगः, विषादं प्राप्नोति, दुःखं प्राप्नोति। वयं सर्वे अपि जीवनप्रयाणे दुःखं प्राप्नुमः। अत्र तामसगुणम् आगच्छति। सामान्यतया वयं तु रजोगुणात्मकः वा सात्विकगुणात्मकः वा इति भवेम। किन्तु अत्र किञ्चित् ममकारम् इति आगच्छति चेत् तामसगुणं वयं प्राप्नुमः इति अत्र अस्माकं भगवद्गीतायाः प्रथमाध्यायं सम्यक् सूचयति। तदनन्तरं झटति किं भवति, गुरुः श्रीकृष्णपरमात्मा निन्दनं करोति, अर्जुनस्य निन्दनं करोति। झटति अर्जुनः रजोगुणं प्राप्नोति, मया किमपि कर्तव्यम् इति प्राप्नोति। तस्मिन् समये एव प्रश्नं करोति, परमात्मा वदति युद्धं करोति इति। तदनन्तरमेव झटति अर्जुनः प्रश्नं करोति, किं कर्तव्यं, साङ्ख्ययोगं वा कर्मयोगं वा।
तत्र आरभ्य परमात्मा कर्म किमस्ति, कर्म कथं कर्तव्यम् इत्यादि विषयान् बोधयति। तदनन्तरं साङ्ख्ययोगमपि बोधयति। वयं पश्यामः चेत् ततः एव भगवद्गीता सम्पन्नं भवति। किन्तु तदनन्तरम् अर्जुनः यथा वयं गुरून् प्रश्नं कुर्मः तथैव अर्जुनः अपि भगवन्तं प्रश्नं करोति। एतत् किमस्ति, एतत् किमस्ति, एतत् किमस्ति, एवमेवं। तत्र वयं पश्यामः चेत् अष्टादशाध्यायानां त्रिविध षट्काः इति भागं कृतमस्ति। कर्मषट्कः इत्युक्ते कर्म कथं करणीयं, कर्म इत्युक्ते प्रतिदिनं वयं कुर्मः प्रति पनि, एव्री डीड, एव्री वर्क कथं कुर्मः इति प्रप्रथमम्। अत्र कर्म कथं करणीयम् इति विषये किञ्चित् ज्ञानं प्राप्तव्यम्। तदनन्तरं वयम् अनन्तरषट्कमस्ति भक्तिषट्कम्। भक्तिषट्के किं भवति? परमात्मा ज्ञानं किमस्ति, विज्ञानं किमस्ति बोधयति। तदनन्तरं किं तद् ब्रह्म इत्यादि अर्जुनस्य प्रश्नानां, सप्तप्रश्नानां समाधानमपि ददाति। तदनन्तरं किञ्चित् अग्रे अपि वदति, भवन्तः सर्वे मां मनुष्यः इति चिन्तयन्ति, किन्तु अहं मनुष्यः नास्मि। एवम् उक्त्वा परमात्मा वदति, यत् करोषि मदर्पणं करोतु, यत् कर्म भवान् करोति मदर्पणं करोतु, तत् एव भक्ति। अतः एव भक्तिषट्कम् इति अत्र भवति। तदनन्तरं तु अर्जुनः मोहविषये एवं सर्वं ज्ञानं प्राप्नोति। तत्र अर्जुनः वदति, मोहोऽयं विगतो मम, मम मोहं तु गतं, कृपया भवन्तं द्रष्टुम् इच्छामि। भवान् दशमोऽध्याये बहवः विभूतयः बोधितवान्, अहं द्रष्टुम् इच्छामि इति वदति। तत्र परमात्मा वदति, भवान् मां द्रष्टुम् अशक्तः, द्रष्टुं न शक्नोति इति वदति परमात्मा। अत्र अहं ज्ञानचक्षुं ददामि इति वदति। तत्र परमात्मा दर्शनं ददाति। तदनन्तरम् अर्जुनः द्वादशोऽध्याये किञ्चित् सगुण निर्गुण इत्यादि विषयान् अधिकृत्य प्रश्नं करोति। अस्तु, तदनन्तरम् आगच्छति ज्ञानं। प्रप्रथमं तु कर्म। किञ्चित् कर्म कथं कर्तव्यम् इति ज्ञास्यामः चेत् भक्ति कथं करणीयम् इति अत्र परमात्मा वदति। परमात्मा किं वदति? यत् करोषि मदर्पणं करोतु इति वदति। एतदस्ति भक्ति। भक्त्यां परमात्मनः वयं प्रदर्शयामः, तदेव ज्ञानम् इति। अन्यत् षट्कमस्ति ज्ञानषट्कं। तत्र परमात्मा विना प्रश्नया विवरणं करोति, यथा गुरुः करोति। गुरुः तु एकवारं शिष्यः ज्ञानी भवितुम् अर्हति इति चिन्तयति चेत् किं करोति? सर्वं वदति। एवमेव परमात्मा कृष्णः अपि अत्युत्तम गुरुः अस्ति। सः अपि अत्र सगुण निर्गुण उपासना किं भवति, तदनन्तरं विभागं वदति। क्षेत्रं किमस्ति, क्षेत्रज्ञः किमस्ति, अत्र क्षेत्रज्ञ विभागः इति। तदनन्तरं गुणत्रय विभागमपि वदति। गुणत्रय विभागे किं वदति? अत्र गुणम् इति अस्ति, बन्धनं करोति इति परमात्मा वदति। सत्वगुणं तु उत्तमगुणम् इति वयं चिन्तयामः, किन्तु अत्र परमात्मा वदति सत्वगुणे संगत्वेन मम ज्ञानमस्ति, मम बुद्धिः अस्ति, अहं भगवद्गीतां जानामि, अहं रामायणं जानामि इत्यादि ज्ञानबन्धनकारणात् ज्ञानं
बध्नाति सात्विकजनान्। तदनन्तरं वदति रजोगुणं। रजोगुणं किं भवति? अस्माकं मनुष्याः वयं पश्यामः चेत् समाजे लोके रजोगुणयुक्ताः एव सर्वे। रजोगुणम् इत्युक्ते धनसम्पादनं, स्वार्थम् इत्यादि विषयानि। तदेव जीवनम् इति ते चिन्तयन्ति। तदस्ति रजोगुणं। तदनन्तरमस्ति अत्र पश्यन्तु, अर्जुनः रजोगुणयुक्तः भवति। अत्र परमात्मा वदति युद्धं करोति इति, सः तु चिन्तयति युद्धं करिष्यामि इति। तत् रजोगुणमस्ति। प्रथमोऽध्याये यदा विषादं प्राप्नोति तदस्ति तामसः, इत्युक्ते अन्धकारः। अन्धकारजनाः किं करोति? अन्धकारे तिष्ठन्ति, अत्र वितण्डवादं करोति इति। प्रमाद आलस्य निद्राभिः तेषां लक्षणानि स्वरूपाणि इति परमात्मा अत्र गुणत्रयविभागयोगे अस्ति। अत्र गुणत्रयविभागस्य तदनन्तरविषयमेव अस्मिन् सप्तमोऽध्यायः श्रद्धात्रयविभागः इति। अस्तु, तदनन्तरं पुरुषोत्तम व्याप्ति, तदनन्तरं दैवासुरसम्पद्विभागयोगः। ह्यस्तने दिने अस्माकं डॉक्टर वरलक्ष्मी महोदये सम्यक् रूपेण उक्तवती। दैवासुरसम्पद्विभागः, दैव सम्पत् किमस्ति, असुरसम्पत् किमस्ति इति अपि वदति। अस्तु, इदानीं अस्माकम् अद्यतन अध्यायस्य आरम्भं करोमि। श्रद्धात्रयविभागयोगः। अत्र षोडशोऽध्यायस्य अन्ते अन्तिमश्लोके परमात्मा एवं वदति, शास्त्रम् एव प्रमाणम् इति परमात्मा वदति। शास्त्रं न जानाति चेत् मनुष्यः किमपि करोति, सुष्ठु न करोति, साधु न करोति, दोषं करोति इति परमात्मा वदति। अस्माकं भावं तु एवं भवति, एवं वा, शास्त्रपठनम् आवश्यकं वा इति अस्माकं भावना भवति। अस्मिन् अध्यायस्य श्रद्धत्रयोऽध्यायस्य प्रारम्भे अर्जुनः प्रश्नं करोति, प्रभो, अत्र अहं शास्त्रं न जानामि, किन्तु श्रद्धया निष्ठया पूजां करोमि, प्रार्थनां करोमि, मम कर्तव्यं कर्म करोमि। अत्र मम निष्ठा, मम श्रद्धा सत्वं वा, नो चेत् रजोगुणं वा, नो चेत् तमोगुणं वा इति अर्जुनः पृच्छति। तदनन्तरमेव परमात्मा सप्तदशोऽध्यायस्य आरम्भं करोति। आरम्भं कृत्वा किं वदति? अत्र श्रद्धा इति अत्र त्रिगुणाः सन्ति, तामस, राजस, सात्विक। एतानि प्रकृतिगुणानि सन्ति इति। अत्र प्रथमश्लोके, द्वितीयश्लोके एव परमात्मा वदति स्वभावजा इति। स्वभावजा इत्युक्ते मनुष्यः परम्परया, इत्युक्ते गत जन्मासु प्राप्यति एतत् स्वभावम् इति। स्वभावजा भवति अस्माकं गुणम्। अस्माकं गुणं राजसं वा, तामसं वा, सात्विकं वा इति स्वभावजम् इति अत्र परमात्मा वदति। अस्तु, अमरेन्द्र महोदय नमस्कारः। अहं
किञ्चित् समयपर्यन्तम् अग्रे गच्छामि। अय्यो कृपया अनुवर्तन्तु महोदय, तदनन्तरं भवान् अनुवर्तन्तु कृपया। भवान् विलम्बेन आगच्छति सत्यं इति सत्यं, क्षम्यतां। तदर्थं यदि भवान् एव सम्पूर्णां कक्ष्यां स्वीकरोति चेत् मम इतोपि आनन्दः। तर्हि तथा कृपया तद्विषये, तत्र अद्य मुख्यवक्ता न लब्धः इति कारणेन अहं चितः इति ज्ञातं मया। तदर्थं किञ्चित् कथञ्चित् एतत् समापनीयम् इति कारणेनैव आगतं मया। तदर्थं यथावकाशं भवतः, यदि भवान् सम्पूर्णं वक्तुमिच्छति चेत् मम इतोपि आनन्दः। धन्यवादः। अहं तु एवं वदामि, अहं तु भवतः अपेक्षया ज्येष्ठः अस्मि वयसि, किन्तु भवान् तु मम गुरुतुल्यः एव। भवान् आज्ञा ददाति चेत् अहम् अग्रे प्रयत्नं करोमि, प्रयत्नं करिष्यामि। यत्र कुत्रापि किञ्चित् दोषमस्ति चेत् अन्ते भवान् कृपया दोषपरिहरणं यथा यथा भवान् करोति सर्वदा दिने दिने तत्रापि करोति इति प्रार्थये। अस्तु अस्तु अस्तु। अत्र परमात्मा वदति श्रद्धा त्रिविधं, किन्तु श्रद्धा स्वभावजा इति। अर्थात् परम्परया पूर्वजन्मासु वयं यत् प्राप्नुमः तदेव स्वभावजा इति। अस्तु। तदनन्तरं वदति श्रद्धा इति अन्तःकरणरीत्या भवति इति। अर्थात् जीवनविधानं, वयं मनुष्यस्य जीवनविधानं पश्यामः चेत् सः कथं कार्यं करोति, कस्मिन् श्रद्धया सः कार्यं करोति, सात्विकश्रद्धया करोति वा, तामसश्रद्धया करोति वा, राजसश्रद्धया करोति वा इति वयं द्रष्टुं शक्नुमः। इत्युक्ते अत्र जीवनविधानं पश्यामः चेत् मनुष्यस्य श्रद्धा कियत् श्रद्धा अस्ति इति वयं ज्ञातुं शक्नुमः इति परमात्मा वदति। अस्तु। तदनन्तरं वदति कथं ज्ञायते इति। मनुष्यः देवानां पूजनं करोति, देवानां पूजयति चेत् सः सात्विकमनुष्यः, सात्विकश्रद्धालुः इति वयं निश्चयं कर्तुं शक्नुमः। ये मनुष्याः यक्षान् राक्षसान् पूजयति ते सर्वे राजसाः इति वयं ज्ञातुं शक्नुमः। ये प्रेतगणान् भूतगणान् प्रार्थयति पूजयति ते सर्वे तामसजनाः इति परमात्मा बोधयति। अत्र देवतान् इत्युक्ते वयं सर्वे पूजयामः। श्रीकृष्णः वा, गणेशः वा, सरस्वती देवी वा, किमपि वयं पूजयामः। अत्र यक्षान् राक्षसान् इत्युक्ते किञ्चित् देवाः नास्ति इति। तामसः प्रेतान् भूतगणान् जनाः सन्ति लोके, ते सर्वे तामस श्रद्धालुवः इति वयं वक्तुं शक्नुमः। ते अन्यजनान् प्रति अशुभं वा चिन्तयति, ते तामसजनाः इति अहं मन्ये। अस्तु। अत्र दम्भः, अहङ्कारः, कामं, रागः, घोर उपवासः, व्रतादयः इत्यादयाः अशास्त्रीयाः इति परमात्मा वदति। दम्भः, वयम् अहङ्कारं जानीमः, कामं जानीमः, रागम् इत्युक्ते मोहः, अनुरागः इति। घोर उपवासम् एतदपि, घोर व्रतादयः अपि इत्यादयाः सर्वे अशास्त्रीयाः, शास्त्रे लिखिताः, शास्त्रे
बोधितम् अपि नास्ति। तेषां एवमेव दम्भः इत्युक्ते दर्शनाय अहं महान् भक्तः अस्मि, अहं शुद्धात्मा अस्मि इत्यादि दर्शनाय यत् कार्यं करोति तत् दम्भः इति। अस्तु, ते किं कुर्वन्ति? स्वशरीरस्य कर्षणं कुर्वन्ति इति, बाधां दुःखं कारयति स्वशरीरस्य विषये। अत्र स्वशरीरस्य बाधां जनयति, एवमेव तत्र स्थित जनानां प्रति अपि बाधां जनयति। तत्र परमात्मा वदति, भवान् स्वशरीरस्य कर्षणं करोति चेत् आत्मानः कर्षणम् अपि करोति। आत्मानः इत्युक्ते आत्मा कः? परमात्मा एव। अतः मम कर्षणम् अपि करोति इति वदति परमात्मा। अतः एतत् राक्षसस्वभावः इति। इत्युक्ते इदानीन्तनकाले वयं पश्यामः, जनाः उपवासं कुर्वन्ति, आदिनम् उपवासं कुर्वन्ति। कुर्युः, चिन्ताविषयं नास्ति, किन्तु स्वशरीरस्य कर्षणं कृत्वा न, एतत्तु शास्त्रविहितं नास्ति, शास्त्रेण बोधितमपि नास्ति इति परमात्मा वदति। तदनन्तरम् आहारः, यज्ञः, तपः, दानं च स्वभावजाः इति परमात्मा वदति। तपः इति मानसिक, शारीरिक, वाक् इति। अत्र आहारः, यज्ञः, तपः, दानम् इति त्रिविधाः भवन्ति। तपः तु शारीरिक, मानसिक, वाक्, वाङ्मयिक इति वक्तुं शक्नुमः। वाङ्मयिक इति त्रिविधम्। अत्रापि सात्विकं त्रिविधम्। सात्विकतपः, सात्विक शारीरिकतपः, सात्विक मानसिकतपः, सात्विक वाङ्मयतपः इति परमात्मा अत्र नवविध तपाः सन्ति इति परमात्मा वदति। अस्तु, प्रप्रथमं प्रारम्भं करोति आहारविषये। अत्र अस्माकं गुणकारकं प्रकृतिः अस्ति। अहं चिन्तयामि, वयं किञ्चित् ज्ञातव्यं, अस्माकम् आहारमपि गुणवर्धनाय साहाय्यं करोति। अत्र परमात्मा वदति, सात्विक आहारं कथमस्ति इति। सात्विक आहारम् आयुवृद्धिः, बुद्धिवृद्धिः, शक्तिवृद्धिः, आरोग्यवृद्धिः, सुखप्रीतिकारकः, ये आहारपदार्थाः सन्ति ते सात्विक आहारपदार्थाः। अत्र एवमपि वयं ज्ञातव्यमस्ति, ये मनुष्याः सात्विक आहारं स्वीकरोति ते सात्विकजनाः अवश्यम्। अत्र किं भवति? रस, स्निग्ध, स्थिर, हृद्यपदार्थाः इति परमात्मा वदति। रसपदार्थाः इत्युक्ते क्षीरं वा, शर्करा वा, शुगर् इत्यादयः। स्निग्धपदार्थाः इत्युक्ते नवनीतं, घृतम् इत्यादयः। स्थिरपदार्थाः इत्युक्ते तस्य खादनानन्तरं तस्य सारं बहुकालं शरीरे स्थितं भवति, ते स्थिरपदार्थाः। तदनन्तरं हृद्यपदार्थाः इत्युक्ते सात्विक गुणाभिवृद्धिकारकाः। ये जनाः सात्विक आहारान् खादयति, वयं दर्शनीयं, सः सात्विकः, सः उत्तमः इति परमात्मा वदति, सः उत्तमः इति।
अस्तु तदनन्तरं राजसः राजस आहारम् एवं जानीमः राजसः इत्युक्ते स्वार्थः सर्वदा कार्यं करोति कार्यं करोति कार्यं करोति किमपि न करोति कार्यमेव करोति कार्यं करोति कामकारणात् अत्र निष्कामकारणात् कार्यं न करोति तत्र किं भवति तस्य आहारपदार्थाः वयं पश्यामः चेत् सः दुःख शोक अनारोग्यकारकाः आहाराः एव खादन्ति इत्युक्ते कटु आम्ल लवण अति उष्ण तीक्ष्ण इत्युक्ते कारं तीक्ष्ण दाहजनक आहारान् खादन्ति तदनन्तरं तामसः इत्युक्ते अहं दृष्टवान् अस्मि विदेशे अत्र शीतलयन्त्रम् अस्ति फ्रिड्ज् इति अस्ति फ्रिड्ज् मध्ये ते स्थापयन्ति स्थापयित्वा पुरातनवस्तूनेव खादन्ति कथम् एवं करोति अहं न जाने किन्तु अत्र रसहीनः भवति दुर्गन्धसहितः अपि भवति अवशिष्टम् अत्र किञ्चित् खादनीयं तदनन्तरं फ्रिड्ज् मध्ये स्थापनीयम् अन्यत् दिनम् अपरं दिनं वा तदपरं दिनं वा तस्य भोजनं स्वीकरणीयम् एतत् गुणमस्ति तामसगुणम् इत्युक्ते अन्धकारः इति परमात्मा वदति अस्तु तदनन्तरं वदति यज्ञाः यज्ञानां विषये परमात्मा वदति पुनः सात्विकयज्ञमस्ति राजसयज्ञमस्ति तामसयज्ञमपि अस्ति अस्तु अत्र शास्त्राणि अस्माकं शास्त्राणि एव किमर्थं वेदमपि राजसूययागं पुत्रकामेष्टियागम् इत्यादि फलसम्पादनार्थम् इत्युक्ते पुत्रान् प्राप्त्यर्थं राज्यं प्राप्त्यर्थं यज्ञं कर्तुं शक्नोति इति वेदाः वदन्ति पुराणान्यपि अस्माकं शास्त्राण्यपि वदन्ति किन्तु अत्र परमात्मा वदति शास्त्राणाम् आचरणं तु सात्विकमेव किन्तु यज्ञं कर्तव्यं मया फलकारणात् न निष्कामयज्ञं मया कर्तव्यम् इति विचिन्त्य यज्ञं कर्तव्यम् अत्र भगवन्तं प्रति भक्त्या यज्ञं कर्तव्यम् एतत् यज्ञमेव सात्विकयज्ञम् इति परमात्मा वदति अस्तु तदनन्तरं राजसयज्ञं वयं तु चर्चां कृतवन्तः राजसः स्वार्थं फलापेक्षया कार्यं करोति सः तु यदा यदापि सः यज्ञं करोति तदा तदा फलार्थमेव करोति लाभसम्पादनार्थमेव करोति अत्र सः तु शास्त्रविहित विधिविधानानाम् अनुसरणं तु करोति किन्तु फलापेक्षा अधिकं भवति अस्तु किम् अत्र किं भवति अत्र अस्माकं चतुर्विधपुरुषार्थानि इति वदामः खलु धर्मं विहाय अर्धकामप्राधान्यता एव तत्र भवति अर्धकामात्मकयज्ञं वयं कुर्मः चेत् इहलोके नास्ति परलोके अपि सुखं न प्राप्नुमः सुखं न मिलति एवम् अत्र एवमेव केचन राजसमनुष्याः किं कुर्वन्ति स्वयं कृत विधिविधानान् अनुसृत्य स्वस्य वैभवदर्शनाय
यज्ञं करोति तदपि राजसयज्ञम् इति। अस्तु, तदनन्तरं अत्र उत्तम उदाहरणमस्ति दक्षयज्ञं, दक्षमहोदयस्य यज्ञम् अस्ति, एतद् राजसयज्ञम् इति। अस्तु, तामसयज्ञं तु तत्र अन्धकारमस्ति, शास्त्रं नास्ति, अत्र अन्नदानं नास्ति, मन्त्रं नास्ति, ब्राह्मणानां प्रति वा ज्येष्ठानां प्रति वा दानं नास्ति, श्रद्धा तु नास्ति एव। यज्ञं यत् क्रियते तत् तामसयज्ञं, किमपि फलितं नास्ति, लाभं नास्ति। अत्र यज्ञं कर्तव्यम् इति एव करोति, किन्तु अत्र श्रद्धा नास्ति। यज्ञं करोति, अत्र वयं पश्यामः, सत्यनारायणव्रतं करोति, तस्मिन् समये एव तत्र पश्यति, एवं भवति वा, एवम् अभवत् वा, एवं किमस्ति, एवमेव चिन्तयति, तत्र श्रद्धा नास्ति। एतदेव तामसयज्ञम्, अन्धकारमेव अस्ति। अस्तु, तदनन्तरं तृतीयमस्ति, वयं तपाः त्रिविधाः भवन्ति। अत्र वयं 9 तपाः भवति। कारणं किं? शारीरिक, वाङ्मयिक, मानसिक इति 3 तपाः सन्ति इति। अस्तु, प्रप्रथमं सात्विकं तपम्। अस्तु, अत्र किं भवति? शारीरिकम् इत्युक्ते शरीरं धर्मं कर्तुं साधनम् इति खलु वयं शृणुमः। अत्र शरीरम् उपयोगं कृत्वा तपः क्रियते। अत्र तपः इत्युक्ते किं? तापं करणीयम्। तापकरणे किं भवति? शरीरे स्थित दोषानां निवारणं भवति। अत्र तपसः लक्ष्यम् एवमेव, देव ब्राह्मण गुरु ज्ञानिनां पूजा कर्तव्या इति, शरीरे कर्तव्या इति। अत्र नमस्कारं वा, पादपूजा वा, पादस्पर्शनं वा, एवं तपमेव। तत्र किं भवति? शरीरे स्थितदोषाः निवारयन्ति इति। नियतरूपेण पूजां करणीयम् इति अपि परमात्मा वदति। गुरुपूजा अपि करणीयं, गुरुः परमात्मा इति, गुरुदेवः इति अपि अस्ति। अत्र गुरुपूजा इत्युक्ते गुरुः एव नास्ति, जननी अपि गुरुः, जनकः अपि गुरुः। अत्र ज्येष्ठाः सन्ति, वयसि ज्येष्ठाः सन्ति, ज्ञानं दृष्ट्या ज्येष्ठाः सन्ति, बुद्ध्या ज्येष्ठाः सन्ति, जीवनविधाने ज्येष्ठाः सन्ति, तेषां प्रति अपि पूजा करणीयम् इति अत्र तपः, सात्विकतपः इति वदति। अस्तु, अत्र ब्राह्मणपूजा अपि कर्तव्यं। ब्राह्मणः इत्युक्ते जन्मनि ब्राह्मणः इति नास्ति, ब्राह्मण्यं यः अनुसरणं करोति सः ब्राह्मणः, तेषां प्रति अपि पूजां करणीयम् इति वदति। अस्तु, तदनन्तरं वाङ्मीयतपः। वाङ्मीय अहं न सम्यक् जानामि, वाङ्मीय इति सम्यक् वा न वा इति पदं, किन्तु वाक् यत् वयं वदामः सम्यक्तया वक्तव्यम् इति। अत्र वयं किमपि वदामः चेत् अन्येषां प्रति विवेकजनकः भवेत्। विवेकजनकवाक्यं नास्ति चेत् किमर्थं वक्तव्यं? न आवश्यकम्। अतः विवेकजनकवाङ्मयं तपः इति परमात्मा वदति। वयम् अन्येषां प्रति उद्वेगजनकवाक्यं वदामः चेत् तत्
वाङ्मय सात्विकं नास्ति इति परमात्मा वदति। अस्तु, यत् वयं वदामः तत् प्रियं भवेत्, तत् हितं भवेत् इति। अत्र प्रियवाक्यं किं करोति? प्रियवाक्यं झटति तस्मिन् क्षणम् एव लाभं ददाति, श्रेयं ददाति। हितं किं करोति? अदृष्टलाभं ददाति। इत्युक्ते भविष्यत्काले किञ्चित् लाभदायकं भवति इति हितम्। अतः यावत् वयं वदामः अन्येषां प्रति विवेकजनकं वक्तव्यं, तदनन्तरं प्रियवाक्यं हितवाक्यं वक्तव्यम् इति परमात्मा सूचयति। एतदस्ति सात्विक वाक् तपः इति। अस्तु, तदनन्तरं मानसिक तपः इत्युक्ते मानसिक शान्तिः इति। किं भवति? मनसि शान्ति भवति चेत् मुखे अपि मुखं फेस् इस् द इंडेक्स ऑफ द माइंड इति आंग्लभाषायां वदामः। मनसि शान्तिः अस्ति चेत् मुखे अपि शान्तिं द्रष्टुं शक्नुमः इति मानसिक तपः। अस्तु, तदनन्तरम् अन्यत् अपि भवति। किं भवति? मनसि शान्तिः अस्ति चेत् इन्द्रियाः अपि शान्तिम् अनुभवन्ति। अत्र इन्द्रिय मौनं भवति। अस्तु, अत्र शान्तिः, मानसिक शान्तिः कथं भवति इत्युक्ते विषाद विकाररहित मनोस्थितिः। अत्र चित्तविकार योगशास्त्रे प्रप्रथमसूत्रमस्ति चित्तविकार निवारणम् इति। अहं सम्यक् न जानामि, न स्मरामि। क्षम्यतां महोदय, चित्तवृत्तिनिरोधः। चित्तवृत्तिनिरोधः इति। धन्यवादः। चित्तवृत्तिनिरोधः इति योगम्। अत्र शान्तिः, अत्र विकाररहितं, चित्तवृत्तिरहितं। किं भवति? मनः प्रकृतिं पश्यति। प्रकृति मध्ये बहवः गुणाः, त्रिगुणात्मकं प्रकृतिः। तत् प्रकृतिं दृष्ट्वा मनः विकारं मनः ग्रहणं करोति। तस्मिन् ग्रहणे चित्तवृत्तिः भवति। चित्तवृत्तिः विकारं जनयति। एतत् चित्तवृत्ति नास्ति चेत् विकारं न भवति, विकारं नास्ति चेत् विषादमपि न भवति। एतत् स्थितिः, सा स्थितिः एव शान्तस्थितिः इति। एतत् स्थितिः एव मानसिक तपः इति परमात्मा वदति। अस्तु, अत्र अन्यत् अपि वदति, साक्षीभूतस्थितिः अपि वदति। अत्र किमपि चित्तवृत्ति चलेत्, किमपि मनोवृत्ति अपि चलति, किन्तु साक्षीभूतः भवतु इति परमात्मा वदति। अस्तु, तदनन्तरं सात्विक तपः वयं दृष्टवन्तः। अन्यत् श्लोके परमात्मा वदति, एताः सात्विकाः एव, किन्तु फलापेक्षं विना करोति चेतेव ते त्रयः अपि सात्विकाः इति परमात्मा वदति। अत्र मुख्यविषयमस्ति, फल सहितं भवति चेत् विकारः एव। अत्र तदनन्तरं किं भवति? अस्माकं ममकारं भवति,
क्रोधं भवति, द्वेषं भवति, सर्वम् आगच्छति। अतः एव फलापेक्ष विना क्रियते चेदेव सात्विकतपः इत्युच्यते इति वदति। अस्तु, तदनन्तरं राजसतपः, पुनः स्वार्थं। किं करोति? सत्कारः, गौरवं, पूजा इत्यादीन् प्राप्त्यर्थं यः तपः क्रियते सः राजसतपः। अत्र जनाः किं कुर्वन्ति? एवमेव कुर्वन्ति। सत्कारम् आवश्यकं, गौरवम् आवश्यकं, पूजा आवश्यकम्। एतत् तपमस्ति राजसतपः इति। अस्तु, तदनन्तरं केचन साधुजनाः सन्ति। ते किं कुर्वन्ति? काषाय वस्त्रधारणं कुर्वन्ति, दण्डं धरन्ति, ध्वजं धरन्ति। अत्र सम्यक्तया त्रिदण्डी अस्ति चेत् वरं, किन्तु दम्भेन करोति, एतदपि राजसतपः इति। अस्तु, एषः तपः तु इहलोके वा परलोके वा फलं न ददाति, मोक्षमपि न ददाति इति परमात्मा वदति। अस्तु, अनन्तरं तामसतपः इत्युक्ते आत्मपीडा परपीडा इति एव। अत्यन्त प्रामुख्य उदाहरणमस्ति रावणः। रावणः किं कृतवान्? तस्य कृते अपि सः पीडनं कृतवान्, अन्येषां प्रति पीडनं कृतवान्। अन्ते किं प्राप्तवान्? किमपि न प्राप्तवान् अन्ते। इति तामसतपः इति। अस्तु, तदनन्तरम् अस्ति दानं, त्रिविधं दानम्। अस्तु, पुनः दानकर्तव्यसमये अपि मम समीपे अत्यधिकं धनम् अस्ति, अत्र शास्त्रविहित मार्गम् अनुसृत्य मया दानं कर्तव्यम् इति सात्विकदानं। कर्तव्यम् इति एवमेव। अत्र दानकरणानन्तरम् अहं दानं करोमि, तदनन्तरं पुनः चिन्तयामि, सः नमस्कारं करोति वा न करोति वा, सः पुनः मम कृते उपकारं करोति वा न करोति वा। एवमेव सः भविष्यत्काले उपकारं करोति इति विचिन्त्य दानं करोमि। एवं चेत् सात्विकदानं नास्ति। सात्विकदानं तु मया दानं कर्तव्या इति एव, दानं कर्तव्यम् इति एव। दानं करोतु, विस्मरणं करणीयम्। अस्तु, एवमेव अन्यदपि परमात्मा वदति, देशे काले च पात्रे च इति। अत्र देशे इत्युक्ते देवालयं गच्छतु, तत्र दानं करोतु। नो चेत् अस्माकम् अयोध्या अस्ति, काशी अस्ति, तत्र गच्छतु। अत्र देशम्, उत्तमदेशं, पवित्रदेशं गत्वा तत्र करोतु, काले करोतु। अस्माकं बहुविध पुण्य कालानि सन्ति, इत्युक्ते संक्रान्ति वा, नो चेत् गीता जयन्ती काले वा, तस्मिन् समये करोतु दानम्। एतत् सात्विकदानं भवति इति अत्र आवश्यकता नास्ति। अत्र दानं कर्तव्यम् इति कर्तव्यम्, अस्तु, किन्तु देशं कालं पात्रता अपि दृष्ट्वा कुर्मः चेत् वरम् इति परमात्मनः अभिप्रायः। अस्तु, तदनन्तरं दरिद्राणां, साधूनां, उत्तमब्राह्मणानाम् इत्यादीनां प्रति अपि यत् दीयते, यत् दानं करोति, तत् सात्विकं दानम् इति परमात्मा वदति। तदनन्तरं राजसं दानं, पुनः स्वार्थं, प्रत्युपकारम् आवश्यकं, तदा एव दानं करोति। एतत् नास्ति, किन्तु राजसगुणं, तत्र कार्यं
कार्यं करोति अहं दानं करोमि अतः सः मम कृते दानं करोति इति। अस्तु, उत्तम उदाहरणमस्ति, वयं देवालये गच्छामः, तत्र धनं दद्मः परमात्मनं प्रति। कारणं किं? व्यापारं। परमात्मा धनं स्वीकरोतु, अधिकं धनं ददातु, इति तु व्यापारम्। एतदस्ति राजसदानं। कर्तव्यं किमस्ति? अत्र देवालयमस्ति, अस्माकं सनातनधर्मः अस्ति, अत्र सनातनधर्मस्य वृद्धिः भवेत्, अतः मया दानं कर्तव्यम् इति विचिन्त्य दानं करोतु, सम्यक्। किन्तु किमपि प्राप्तुं दानं करोति चेत् एतत् दानं नास्ति, राजसदानमस्ति, त्यक्तव्यमस्ति, एतद् दानं मा करोतु इति वदति परमात्मा। अस्तु, एतस्य दानस्य, राजसदानस्य फलं किम् अस्ति, किं भवति? देवालयं गत्वा प्रार्थनां करोमि, मम पुत्रस्य कृते प्रथमश्रेणीं प्राप्नुयुः इति अहं प्रार्थनां करोमि। प्रार्थनानन्तरं प्रथमश्रेणीं मम पुत्रः न अप्राप्तं, दुःखं। किमपि प्रार्थयामः चेत् फलं न प्राप्नुमः चेत् दुःखमेव। अतः राजसदानं कुर्मः चेत् दुःखं प्राप्नोति इति परमात्मा वदति। तदनन्तरं तामसदानं। तामसदानं तु किं भवति? चोराणां प्रति, अलसानां प्रति, मध्यसेवकानां प्रति दानं करोति, अशुभ्रप्रदेशे करोति, अपुण्यकाले करोति। अत्र निन्दां कृत्वा करोति। वयं कारयाने गच्छामः, कोऽपि भिक्षुकः आगच्छति, निन्दां कृत्वा दानं कुर्मः, एवं नास्ति। एतत्तु अन्धकारमेव, मनो अन्धकारमेव, तामसदानमेव, एवं मा करोतु इति परमात्मा वदति। अस्तु, इदानीं पर्यन्तम् आहार यज्ञ दान तपादीनां सात्विक राजस तामस विभागान् परमात्मा बोधितवान्। अत्र सात्विक गुणमेव उत्तमम् इति परमात्मा दृढतया उक्तवान्। तदनन्तरं राजसः तामसः च त्यक्तव्यम् एव। एवमेव नास्ति, ये जनाः राजसाः तामसाः तेषां सान्निहित्यम् अपि त्यक्तव्यम् इति परमात्मा वदति। अस्माकं सात्विकप्रयाणं कर्तव्यम्, असात्विकं किमपि अस्ति त्यक्तव्यम् इति परमात्मा वदति। अस्तु, अत्र परमात्मा एव पुनः अन्यत् विषयं स्वीकृत्य समाधानं ददाति। अस्तु, प्रारम्भे अर्जुनस्य प्रश्नः कः? मया शास्त्रज्ञानं नास्ति, श्रद्धया अहं सर्वं करोमि, मम पूजा श्रेष्ठं वा, मम पूजा सात्विकं वा, राजसं वा, तामसं वा इति अर्जुनः पृच्छति। परमात्मा एतत् सर्वं वदति। अन्ते परमात्मा एव वदति, शास्त्रज्ञानं नास्ति इति कारणात् मया कृतं कार्यं दोषयुक्तं भवितुम् अर्हति। अहं दोषं करोमि, अहं श्रद्धया सचरणव्रतं करिष्यामि, अत्र किञ्चित् अहं शास्त्रं न जानामि, किञ्चित् दोषं करोमि, किं कर्तव्यं? परमात्मा एव प्रश्नं कृत्वा समाधानमपि ददाति। अत्र परमात्मा वदति, ओम तत्सत् इति पदस्य प्रयोगं करोतु, दोषपरिहारं भवति। अत्र ओम तत्सत् इति एकस्य पदस्य उपयोगं करोति वा? नो चेत् ओम इति पृथक्, तत् इति पृथक्, सत्
अपि पृथक् उपयोगं करोतु, चिन्ताविषयं नास्ति। एकं पदम् ओम तत्सत् इति ब्रह्मणः नामधेयमस्ति। ओम इति ब्रह्मणः नामधेयमेव, तत्तपि ब्रह्मणः नामधेयमेव, सत्तपि ब्रह्मणः नामधेयमेव इति वदति। अत्र यज्ञसमये ब्राह्मणाः पण्डिताः महानुभावाः किं कुर्वन्ति? ओम इति उक्त्वा प्रारम्भं करोति, ओम इति उक्त्वा अन्तमपि कुर्वन्ति। अत्र किमपि दोषाः भवेत् चिन्ता नास्ति। अत्र अस्माकं ध्यानं तु सर्वेषां सर्वदा ओम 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 परमात्मा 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 इति भवति। अतः दोषं नास्ति, दोषं कुर्मः चेदपि चिन्ताविषयं नास्ति इति परमात्मा वदति। एवमेव ओम तद्ब्रह्म ओम तद्वायुः इति अस्माकं प्रयोगमस्ति। ओम इति ब्रह्म एव, अतः ओम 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 करोतु इति। तदनन्तरं वदति तत् पदस्य प्रयोगं। तत् इत्युक्ते परमात्मा। ओम तत् ब्रह्म इति, तत् इत्युक्ते परमात्मा एव। अतः तत् पदं उपयोगं कृत्वा यज्ञसमये किं भवति? फलापेक्षरहितं भवति मनस् भूत्वा सम्यक्तया अस्माकं ध्यानं तत् इति भवति, इत्युक्ते ब्रह्मणः प्रति भवति। अतः तत् प्रयोगमपि समीचीनमिति परमात्मा वदति। तदनन्तरं सत्, सत् इत्युक्ते साधु। सत् इत्युक्ते अत्र अस्ति, अत्र पुस्तकमस्ति, वृक्षः अस्ति, पटः अस्ति, घटः अस्ति इत्यादि अस्ति इति। किन्तु परमात्मा नित्यः, परमात्मा श्रेष्ठः इत्यपि सत् पदस्य प्रयोगम्। अतः सत् परमात्मा एतस्य पदस्य प्रयोगमपि पण्डिताः कुर्वन्ति। अस्तु, अनन्तरं अतः यज्ञ दान तपादिकार्याणि अशास्त्रीयाणि चेदपि ओम तत्सदिति श्रद्धया उच्चार्यते चेत् तानि कार्याणि सात्विक कर्माणि भवन्ति इति परमात्मा दृढ़तया सम्यक्तया वदति। ओम तत्सदिति। अत्र किं भवति? वयं पूजां कुर्मः, ओम गणेशाय नमः प्रथमवारं वदामः, तदनन्तरं ओम विस्मरामः। एवं न करणीयम्। ओम गणेशाय, ओम विघ्नेशाय, ओम विघ्नेशाय नमः, ओम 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 इति वक्तव्यमेव। अत्र श्रद्धया करणीयम् इति परमात्मा वदति। अन्ते अन्तिमश्लोके परमात्मा वदति अश्रद्धया कृतं कर्म किमपि फलं न ददाति। इहलोके वा परलोके वा किमपि फलं न ददाति, सुखं भोगमपि न ददाति, एवमेव मोक्षमार्गमपि न दर्शयति इति परमात्मा उक्त्वा अस्मिन् अध्यायस्य समापनं करोति। अत्र वयम् एवं ज्ञातुं शक्नुमः, सात्विकश्रद्धा एव कर्तव्यं, सात्विककर्मकर्तॄणां सायुज्यम् एव मोक्षमार्गं दर्शयति इति वक्तव्यम्। अस्तु, अहं तु अन्तिमवाक्यानि वदामि। गीता सम्पूर्णतया पठतु कृपया, गीतायां सम्पूर्णतया अवगच्छतु, तदनन्तरम् अनुसरणं कर्तुं प्रयत्नं करोतु। अत्र गीता प्रचारमपि एवं यावत् शक्यं तावत् अवश्यं करणीयम्। अत्र एकं विषयमस्ति, मोक्षमार्गं प्राप्तुम् इच्छति चेत् पठनं मननं निधिध्यासनम् इति। पठनम् इत्युक्ते प्रप्रथमं भगवद्गीतां पठतु,
पठनम् इत्युक्ते सम्यक्तया अवगच्छतु, अवगमनमपि आवश्यकम्। अस्तु। तदनन्तरं किं कर्तव्यं? मननं कर्तव्यम्। एकवारं कण्ठस्थीकरणं कृतवान्, सम्यक् नास्ति। अत्र अस्माकं कृपालुवर्यः सम्यक् सम्पूर्ण भगवद्गीतायाः कण्ठस्थीकरणं कृतवान्, किन्तु प्रतिदिनं प्रातःकाले 4 सम्पूर्ण भगवद्गीतायाः पठनं करोति, मननं करोति। एतदपि कर्तव्यं, कण्ठस्थीकरणं पुनः मननं। तदनन्तरं निधिध्यासनम् इत्युक्ते भगवन्तं प्रति सर्वदा चिन्तनं करणीयम्। अस्तु। अत्र एकं विषयमपि अहं ज्ञातवान्। अत्र षट्कत्रयम् अस्ति, कर्मषट्कं, भक्तिषट्कं, ज्ञानषट्कं। जीवनसमये किमपि बाधा प्राप्नोति, किमपि विषादं प्राप्नोति, तस्मिन् अध्यायं स्वीकरोतु, पठतु पुनरेकवारं। तत्र समाधानमस्ति। आहारविषये किञ्चित् समस्या अस्ति, अध्यायं पश्यतु, अध्यायं पठतु। मनःशान्तिविषये किमपि समस्या अस्ति, तस्य अध्यायस्य पठनं करोतु। एवं करोति चेत् भगवद्गीता अस्माकं यूजर् मैन्युअल् इति भवितुम् अर्हति। वयं सर्वे लाभमपि प्राप्तुं शक्नुमः। तदनन्तरम् अस्माकः गुरुजनाः सन्ति, काप्रेवर्यः, अमरेन्द्रवर्यः, कृपालुवर्यः, तेषां प्रति दूरवाणीं करोतु, वाट्सप् मध्ये प्रेषयतु, मेसेज् प्रेषयतु। ते अवश्यं समाधानं ददाति। ते सूचयन्ति, अस्तु एवं वा, एतत् श्लोकं पठतु इति। अत्र उपयोगं करोतु। ते सर्वे ज्ञानदानं कर्तुं सिद्धाः भवन्ति। अस्तु। एवम् उक्त्वा अहं विरमामि। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम 17. स्वस्ति। कोऽपि प्रश्नान् प्रष्टुमिच्छति चेत् काप्रेवर्यं पृच्छतु, अमरेन्द्रवर्यं पृच्छतु। गुरु आनंद कुमार संस्कारः गीता सरलीकृतम् इव अस्ति, गीता सिम्प्लिफैड्। तो सः पुस्तकस्य लेखनं कर्तुं शक्नोति। आनन्देन दानविषये शङ्कराभरणं चलनचित्रे प्रयुक्तः अपात्रदानं शब्दः किं तस्य सम्यक् अर्थः महोदय? अपात्रदानं, दानम् अपात्रदानम्। अत्र सम्यक् वदति खलु महोदय। अपात्रता इत्युक्ते ये दानं स्वीकर्तुम् अर्हः। भवान् आगत्य मम कृते दानं ददाति चेत् किमपि साधु वा? नास्ति। अत्र संस्कृतभारती अस्ति, संस्कृतभारत्याः प्रति दानं करोतु। अत्र आवश्यकं, संस्कृतप्रसाराय दानम् आवश्यकं, तत्र दानं ददातु। अत्र कोऽपि मद्यपानं करोति, तेषां प्रति दानं मा करोतु। अत्र भिक्षुकाः अस्ति। एवमेव ब्राह्मणः इत्युक्ते ब्राह्मण्यम् अनुसरति, तेषां प्रति अवश्यं गृहं प्रति आह्वानं दातव्यं, भोजनमपि दातव्यं, धनमपि दातव्यम् इति एव अपात्रता इति अहं मन्ये। अमरेन्द्र महोदयः किमपि अग्रे? भवतः गुरुः बहु बहु धन्यवादाः। भवतः गुरुः अस्तु अस्तु महोदय, ప్రణమస్తే. నమస్కారం అండి. నేను తెలుగులో అడుగుతాను. ప్రవీణ్ మహోదయ్, ఇప్పుడు చెప్పారు కదా దానము తెలుసుకుని దానం చేయాలని. ఇప్పుడు మనము
ప్రయాణం చేస్తుంటాము. దానం చేయమని వస్తూ ఉంటారు. కొందరు చిన్నపిల్లలు ఉంటారు, కొందరు పెద్దలు ఉంటారు. వాళ్ళు ఎలాంటి వాళ్ళు మనకు తెలియదు. అలాంటి స్థితిలో ఎట్లాగ మనం అది వాళ్ళు మంచివారా చెడ్డవారా తెలియదు. ఆ స్థితిలో మనం ఏం చేయాలి? ఎలాగా? ఆ విషయంలో పెద్దగా ఆలోచించాల్సిన అవసరం లేదు మహోదయ అక్కడ. ఎందుకంటే మనకి వాట్సాప్లో వాటిల్లో కూడా మనకి చాలా మెసేజ్లు వస్తున్నాయి. సింపుల్ ఏంటంటే ధనదానం మా కరోతు, వస్తుదానం కరోతు. ఒక వాటర్ బాటిల్ ఇవ్వండి, లేకపోతే బిస్కెట్ ప్యాకెట్ ఇవ్వండి. వాడు ఎవడో తెలియదు మనకి. వాడు అయినా సరే ఆకలిని వచ్చాడు కాబట్టి ఒక బిస్కెట్ ప్యాకెట్ ఇవ్వండి. నేను నా స్వానుభవం, నేను ఎప్పుడు ఏం చేస్తానంటే ఎవరన్నా వస్తే కనుక, ఏమైనా తింటావా, కారులో కూర్చో, తీసుకెళ్తాను హోటల్కి, కావాల్సినంత తిను నువ్వు అంటాను. నేను ఎదురుపడ్డాను. కొంతమంది ఏం చేస్తారంటే వద్దండి డబ్బులు ఇవ్వండి, వద్దండి డబ్బులు ఇవ్వండి, ఇదే అంటారు. డబ్బులే ఇవ్వనని చెప్తాను నేను. అంటే మనకి తెలియనప్పుడు. తెలుసున్నది నేను మళ్ళీ మళ్ళీ అంటాను. అందుకేను సంస్కృత భారతికి చాలా ధనం అవసరం మంచి మంచి కార్యక్రమాలు చేయాలంటే. దానికి మీ శక్తి కొద్దీ మీరు సహాయం, మ్యాక్సిమం మీకు ఎంత శక్తి అంత శక్తితో మీరు తప్పకుండా సహాయం చేయండి అంటాను నేను. అది సమ్యక్ అపాత్ర దానము. ఇలాంటి సమయాల్లో మాత్రం మీరు సింపుల్లీ, అంటే కష్టమని కాదు, చక్కగా చిన్న చిన్న బిస్కెట్ ప్యాకెట్లు క్యారీ చేయండి మీతో పాటు. బిస్కెట్స్ ఇవ్వండి. अहं वित्तकोशे अधिकारी अस्मि. బ్యాంక్స్ విసి ఎండ్ యూజ్ ఆఫ్ ఫండ్స్ అని చూస్తాం. సో అది మీరు చెప్పినట్టు కరెక్ట్. సంస్కృత భారతి, సో ఇట్ విల్ క్యారీ అవర్ సనాతన ధర్మ. ఇంకెవరైనా ఏదైనా చెప్పదలుచుకుంటే అమరేంద్ర వర్య. మహోదయ నమస్కారः. समाप्तं वा? आं महोदय, समाप्तम्. उत्तमम्. अद्य अमरेन्द्रः नागतो वा? आगतवान् महोदय, आगतवान्. अहमस्मि आचार्याः, परं अस्तु, महोदयेन पृष्टम् इतोपि कश्चन समयः अपेक्षितः इति. तर्हि यथा समयं स्वीकरोतु इत्युक्तं मया, तदर्थं मम आवश्यकता न सञ्जाता. स्वागतं. धन्यवादाः आरम्भं करोतु. न आरम्भं न, तत्र समाप्तम् आचार्याः. तत्र सम्पूर्णः अध्यायः उक्तः महोदयेन. तत्र अस्तु, भवान् अपि वदतु. किमपि तत्र सम्पूर्णम् उक्तमेव. तर्हि आचार्याणां तत्र प्रायः ममापि कृपया अत्र भवतु आचार्याः. अधिकं 15 निमेषपर्यन्तं भवतु आचार्यः. तर्हि तत्र महोदयं प्रार्थयामहे 15 निमेषपर्यन्तं तथैव इतोपि 10 निमेषेषु वा गीतायाः 15 निमेषेषु विषये चिन्तनं प्रकटीकरोतु इति. तथैव आचार्याः. तर्हि सर्वेभ्यः ज्येष्ठेभ्यः नमस्कृत्य, तत्र आनन्दकुमारवर्यमपि नमस्कृत्य, अद्य किञ्चित् तत्र महोदयेनापि सर्वं समीचीनम् उक्तम्. अत्र पूर्णतया समग्रतया किमपि तस्य अध्यायस्य विषये किमपि वक्तव्यमस्ति चेत् अहं केवलं सङ्केतरूपेण किञ्चित् उक्त्वा अत्र अहं विरतुम् इच्छामि. वस्तुतः पूर्णतया उक्तमेव महोदयेन. अत्र किमस्ति, पूर्वस्मिन् अध्याये तत्र यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति, न सुखं न पराङ्गतिम् इति भगवता उक्तम्. अत्र वयं लोके पश्येम, बहवः जनाः, केचन विदेशेषु अपि भवन्ति, परं ते तत्र अस्मिन् देशे अपि भूत्वा अद्यत्वे तेषां विद्याविधानस्य कारणेन स्यात्, अन्यत् कारणं किमपि स्यात्, तेषां शास्त्रस्य विषये तावान् परिचयः न स्यात्, परं ते श्रद्धालवः स्युः,
तदर्थमत्र अर्जुनस्य प्रश्नः कश्चन तत्र किञ्चित् वैचित्र्यं दृश्यते। अत्र अर्जुनः कीदृशस्य मनुष्यस्य विषये पृच्छति इति चेत् यः श्रद्धालुः अस्ति परं शास्त्रं न जानाति। तत्र शास्त्रं ज्ञात्वा यः शास्त्रविधिम् उत्सृज्य इति अर्जुनः वदति, सः शास्त्रविधिं ज्ञात्वा उत्सर्गं तु न कोऽपि करोति। तदर्थं तस्य शास्त्रस्य विषये तस्य ज्ञातुं तस्य अवकाशः नास्ति इत्येव अवगन्तव्यं। तदर्थम् अत्र मनोवैज्ञानरीत्या इतोपि अद्यत्वे या स्थितिः दृश्यते तदनुसृत्य कश्चन मुख्यः प्रश्नः अर्जुनस्य इति मम भाति। अत्र ज्येष्ठाः एव प्रमाणं। किमर्थमिति चेत् अद्यत्वे केचन श्रद्धालवः सन्ति परं ते शास्त्रं न जानीयुः। तर्हि तेषां का स्थितिः इत्युक्ते तैः किञ्चित् तत्र उत्तमं कार्यं कुर्युः तेपि इति यः प्रश्नः विद्यते। तदर्थम् अत्र तत्र मनुष्यः यः विद्यते तस्य स्वभावस्य विषये तस्य सत्वं यद् विद्यते, यो यच्छ्रद्धः स एव सः इति भगवता तस्य वस्तुतः अनेकैः जन्मभिः यः स्वभावः प्राप्तः तस्य प्रभावः श्रद्धारूपेण तस्य प्रवर्तने कथं विद्यते इति द्योतयितुं भगवान् अत्र तत्र त्रिविधा भवति श्रद्धा इत्यारभ्य तत्र मनुष्यस्य कथं तस्य प्रवर्तनं कथं श्रद्धया प्रेरितं भवति इति। तदर्थं तत्र वयं सर्वमपि अनुभवामः। प्रायः यः कोऽपि यत्किमपि वदति चेत् अन्यः तत्र स्वस्य अनुगुणमेव स्वीकरोति तस्य अर्थमपि। तस्य कारणं तस्य स्वभावः एव। ईवन् तत्र भगवद्गीताविषयेपि सर्वेपि एकविधमेव सन्देशं तत्र ग्रहीतुं शक्नुवन्ति इति न। तत्र अस्माकं स्वभावः तत्र यद् मया उच्यते अथवा यदहं शृणोमि मम स्वभावमनुसृत्यैव तस्य ग्रहणं करोमि। तर्हि तत्र स्वभावस्य तत्र सत्वं यद् विद्यते तत्र सत्वमित्युक्ते तस्य स्वभावः, पूर्वजन्मभिः प्राप्तः स्वभावः, तस्य प्रभावः अत्यधिकं विद्यते इति। तर्हि कश्चन मनुष्यः तत्र तस्य किं स्वभावं अनुसृत्य प्रवर्तते इति ज्ञातुं कानिचन लिङ्गानि, केचन हेतवः तत्र भगवता प्रदर्शिताः सन्ति। पुनः तस्मिन् व्याजेन तेनैव व्याजेन तत्र यत् सात्विकी श्रद्धाया विद्यते, अत्र सात्विकी श्रद्धायाः लिङ्गं द्योतयितुं किञ्चित् सामान्यं कार्यं यत् आहारसेवनं वा स्यात्, यज्ञः, दानं, तपः, एवं तत्र एतादृशानि कार्याणि त्रिविधैः जनैः कथं क्रियते इति भगवता तेषां अवगमनार्थं कथं तर्हि तेषां तेषां कार्यकरणरीत्या इत्युक्ते तत्र यज्ञः अपि उत्तमं कार्यं, तपः अपि उत्तमं कार्यं, दानमपि उत्तममेव, परं तस्मिन् कार्ये तेषां चिन्तनं, तेषां प्रवर्तनम् अनुसृत्य तेषां स्वभावः कीदृशः अस्ति इति प्रथमः विषयः। पुनः यदि अन्यथा अस्ति चेत् इत्युक्ते रजसि तमसि वा विद्यते चेत् अध्यात्ममार्गे अग्रे गन्तुं ते अपि यदा सात्विककर्ता यज्ञं वा तपः वा दानं वा करोति तथा सर्वैरपि करणीयम् इति द्योतयितुं पुनः तत्र तदर्थम् अत्र द्विविधं दृश्यते। एकमस्ति अस्माकं स्वभावस्य परिशीलनं। यद्वयं जानीमहे भगवद्गीतायाम् औषधानि सर्वाणि सन्ति, परं किम् औषधं सेवनीयम् इत्यस्मिन् विषये प्रथमं तु मम रोगः कः इति मया ज्ञातव्यं भवति। तदनुसृत्य औषधं। सर्वेषां कृते सर्वाणि औषधानि न उपयुज्यन्ते।
कदाचित् अन्यस्य कृते यद् औषधं वर्तते तदन्यस्मै विषरूपेण तस्य प्रभावः भवेत्। तदर्थम् अत्र मुख्यः विषयः अस्माकं दायित्वम् अस्ति, मम कृते इदानीं किम् औषधं भगवता अत्र उक्तं। भगवता तु बहुविधम् अत्र उच्यते। अत्रैव किं यः शास्त्रविधिमुत्सृज्य इत्युक्तं, पुनः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति वदति, पुनः अन्यत्र न सतो विद्यते भावः न अभावो विद्यते सतः इति वदति, पुनः क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु इति वदति। एवं तत्र आपाततः वयं परिशीलयामश्चेत् तत्र वाक्येषु परस्परवैरुध्यम् अन्यूनं भिन्नता तु दृश्यते एव। तर्हि ते एवमेव अनावश्यकतया उक्तानि वाक्यानि न सन्ति। तानि वाक्यानि यथाधिकारं भिन्नैः साधकैः गृहीतव्यानि भवन्ति। तर्हि अहं तत्र कीदृशः साधकः, मम कीदृशः सन्देशः अपेक्षितः इति उत्तमतया अत्र उक्तं। तर्हि मम अवगमनार्थं यत् डयोग्नोसिस्, यत् निदानम् इत्युच्यते, निदानमे प्रधानम् इति तेलुगुभाषायां यदुच्यते तत्र निदानम् इति किञ्चित् विलम्बनम् इति तथा स्वीकुर्वन्ति। वस्तुतः तत्र निदानम् इति चेत् रोगनिदानम् इति। तर्हि अत्र मम रोगनिदानं प्रथमं कर्तव्यं। तदर्थं बहूनि लिङ्गानि अत्र दत्तानि। एतान्यपेक्ष्य एतानि दृष्ट्वा तत्र सर्वैरपि सात्विकाः भवितव्यम् इति, सात्विकैः भवितव्यम् इति अस्मिन् अध्याये उक्तं। पुनः अत्र किञ्चित् अध्यात्मशास्त्रमस्ति इति कारणेन यद्यपि अत्र यत् राजसिकयज्ञः इव दृश्यते, तत्र वस्तुतः न कोऽपि अधिकः दोषः अस्माभिः अनुभूयते। अयं तु तत्र मया यथा ज्येष्ठाः अत्र सन्ति, यदि दोषः अस्ति चेत् यथा अत्र किमुच्यते, उदाहरणार्थम् अहं वदामि, भवन्तः अपि वदन्तु। इदमद्य मया लब्धं, किं तत्र कदाचित् कस्मिंश्चित् अध्याये किं वदति भगवान्, इमं प्राप्स्य मनोरथम् इति अभिप्रायः अस्ति चेत् तत्र कोऽपि दोषः अस्ति चेत् कृपया वदन्तु। इदमद्य मया लब्धम् इमं प्राप्स्य मनोरथम् इति 16 अध्याये भगवान् वदति। तत्र कोऽपि दोषः अस्ति किम्? इदमद्य मया लब्धम् इमं प्राप्स्य मनोरथम् इति यः कोऽपि चिन्तयति चेत् तत्र दोषः अस्ति किम्? कृपया वदन्तु। अवगतं किं मया यदुक्तं? न जानन्ति वा, न अवगतं वा, न वक्तुम् इच्छन्ति वा इति भवतु। अत्र मम उद्देशः एवमस्ति, तत्र त्रयोदशश्लोके वदति। कुत्र? त्रयोदशे अध्याये वा? त्रयोदशश्लोके कुत्र? कस्मिन् अध्याये? भवतु, तस्य कः अध्यायः कः श्लोकः इति मया उक्तं वा? मया पृष्टं किम्? इदम् अद्य मया लब्धम्। मया किञ्चित् ज्ञानम् अत्र एतावत्पर्यन्तं बहवः अध्यायाः मया श्रुताः। इतोपि अपरः अध्यायः विद्यते, सः मया श्रोतव्यः। इदम् अद्य मया लब्धम् इमं प्राप्स्य मनोरथं, तस्मिन् अभिप्राये कोऽपि दोषः अस्ति किम् इति मम प्रश्नः। तस्य उत्तरं किम्? నమస్కారం మహోదయ, నేను తెలుగులో చెప్తాను. చెప్పండి. ఇప్పుడు నా కర్తృత్వం ద్వారా నేను సాధించాను అనుకుంటే తప్పు. లబ్ధం అంటే నేను అందుకున్నాను, పొందినాను అనేసి నా కర్తృత్వం లేదు కానీ పొందినాను అనుకుంటే తప్పు లేదు. తర్हि इदानीं भवता प्राप्तं वा न वा? ప్రాప్తం सम्यक् ప్రాప్తం, అది తప్పు లేదు. उत्तमं, तदेव నా కర్తృత్వం ద్వారా నేను సాధించాను అనుకుంటే మాత్రం తప్పు. तत्र दोषः इति न, अत्रैव किञ्चित् परिशीलनीयम् अस्माभिः। यदि तथा अस्ति चेत् भगवान् एव किं वदति? हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् इति वदति। भयाद् रणादुपरतं मंस्यन्ते त्वां महारथाः इति वदति। त्वां महारथाः भयात् पलायितः इति चिन्तयन्ति इति वदति। तर्हि तत्र उद्देशः कः? तदर्थम् अत्र मम उद्देशः कोऽपि अभिप्रायः भवतां मनसि स्थापनं मम उद्देशः न। तावती सरलता भगवद्गीतायाः सन्देशेषु नास्ति। तत्र विविधाः सन्देशाः बहुविधाः तत्र बहुषु दिक्षु अस्मान् प्रेरयन्ति। तदर्थम् अत्यन्तं जागरूकतया
तत् करणीयम्। इदानीम् अत्र राजसिकयज्ञः कृतः। तत्र राजसिकयज्ञस्य विषये किमुक्तमत्र अहं शेर् अपि तत्र अभिसन्धायतु फलं दम्भार्थमपि चैव यत् इज्यते भरतश्रेष्ठ अभिसन्धायतु फलम् इत्युक्तम्। अभिसन्धाय फलम् इति चेत् फलम् अभिसन्धाय वृष्टेः कृते कश्चन यज्ञं कुर्यात्। अत्र मम उद्देशः कमपि नूतनम् अभिप्रायम् अत्र प्रस्तौतुं नास्ति, तादृशं सामर्थ्यं मम अस्ति इत्यपि अहं न चिन्तयामि। परम् इतोपि अत्यधिकं दायित्वम् अपेक्षितं भगवद्गीतायाः पठने इत्येवं वक्तुम् इच्छामि तावदेव। तत्र किमपि तत्र तथा स्वीक्रियते चेत् तत्र दशरथेनापि यज्ञः कृतः, सः सात्विकयज्ञः वा राजसिकयज्ञः वा यः कोऽपि वक्तुं शक्नोति किम्? राजसिकयज्ञः। तर्हि तत्र दोषः अस्ति वा? दोषः नास्ति। तर्हि इदानीं तत्र मया लब्धम् इति चेत् मम कष्टेनैव किमपि प्राप्तं चेत् मया लब्धम् इत्यनेन इत्यस्मिन् भावे कः दोषः? दोषः नास्ति। तर्हि अत्र दृष्टं किल, एकमेव अभिप्रायं दोषयुतम् इति चिन्तयति, अपरः तद् दोषयुतं नास्ति इति चिन्तयति। एवमेव तत्र मम उद्देशः किमपि अयं दोषः वा न वा इति वक्तुं मम उद्देशः नास्ति। परम् अस्माभिः इतोपि जागरूकैः भवितव्यम् इति कथनमेव पुनः अत्र ज्येष्ठाः सन्ति, तदर्थं तत्र तावन्मात्रम् उक्त्वा अहं मह्यम् इदम् अवकाशं दत्तवद्भ्यः ज्येष्ठेभ्यः नमस्कृत्य अहं विरमामि। आचार्याः भवद्भिरुक्तं भवद्भिरादिष्टं तदपि सम्पन्नं। माया किं? मया लब्धम् इति माया उच्यते। माया न मया, अस्मत्शब्दस्य तृतीय एकवचनं। माया మన ప్రాప్తం అనేది ధర్మ సంబంధమైన వస్తువు ప్రాప్తి అయితే అది మంచిది, అధర్మ సంబంధమైన వస్తువు ప్రాప్తి అయితే మాత్రం మంచిది కాదు. మరైతే సర్వధర్మాన్ని పరిత్యజ్య అనేది ఏంది, ఎట్లా అర్థం చేసుకోవాలి? సర్వధర్మానంటే ఇక్కడ ఒకటే ఉద్దేశము, అంత తేలిగ్గా అర్థమయ్యేది ఏమీ లేదండి ఇక్కడ. కాబట్టి మనకి సాధారణంగా మన మనస్సు ఏమిటంటే, మనకు ఆల్రెడీ ముందే తెలిసినటువంటి సందేశాలని వేరే వాళ్ళ ద్వారా విని మనకి తెలిసినటువంటి సందేశాన్ని ఒక మననంలాగా అర్థం చేసుకుంటూ ఉంటుంది. అది భగవద్గీత విషయంలో ఉపయోగపడదు. ఇక్కడ చూడండి, అక్కడ భగవంతుడు ఏదైతే అర్జునుడు ప్రశ్నించాడో, యహ కిం శాస్త్రవిధి ముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః. అక్కడ మీరు, నేను షేర్ చేస్తాను చూడండి స్క్రీన్, మీకు షేర్ చేయడానికి లేదు ఇక్కడ, పర్మిషన్ లేదు. ఎనీవే, అక్కడ ముందు ఏమిటంటే యహ శాస్త్రవిధి ముత్సృజ్య అన్న పదము భగవంతుడే వాడాడు జస్ట్ 4 శ్లోకాల ముందు. ఆయన ఏమన్నాడు అంటే, యహ శాస్త్రవిధి ముత్సృజ్య వర్తతే కామకారతః అన్నాడు. ఎవరైతే శాస్త్రవిధిని వదిలిపెట్టి తన ఇష్టం వచ్చినట్లు ప్రవర్తిస్తాడో నస సిద్ధిం అవాప్నోతి నా సుఖం నా పరాంగతిం. ఇక్కడ అర్జునుడికి వచ్చిన ప్రశ్న ఏమిటి? అదే యహ శాస్త్రవిధి ముత్సృజ్య, అదే మాటని అక్కడ యహ అని ఆయన ఏకవచనంలో అంటే ఈయన బహువచనంలో చెప్పారు. ఏ శాస్త్రవిధి ముత్సృజ్య, యహ శాస్త్రవిధి ముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః. అక్కడ చూడండి, ఇద్దరు శాస్త్రవిధిని వదిలిపెట్టిన వాళ్లే. ఆయనేమో ఇష్టం వచ్చినట్లు చేసిన ఆయన, ఈయనేమో శ్రద్ధతోటి చేసిన ఆయన. అతని పరిస్థితి ఏమిటి? ఇది ప్రశ్న. అంత తేలికైన ప్రశ్న కాదండి అది. కాబట్టి అక్కడ ఆయన ప్రశ్న ఏమిటి, సమాధానం ఏమిటి అని చెప్పడం కంటే నా ఉద్దేశము అర్థమైంది కదండి. ఏమిటి నా ఉద్దేశము? చాలా క్లిష్టమైన విషయం ఇది, చాలా క్లిష్టమైన విషయం. అందుకని ప్రయత్నించాలి. ఆ ప్రయత్నం కోసం మనం వెచ్చించినటువంటి సమయము సామర్థ్యము అంతా కూడా మన జీవితాన్ని సార్థకం చేసేటువంటివి. ఎందుకంటే ఇది భగవంతుడు మనకి అనుగ్రహించడానికి మనకి చెప్పింది కాబట్టి. తావతేవ అధికమహం తత్ర. ఆచార్యాः ధన్యవాదాः. తదేవ తత్ర క్షమ్యతాం కోపి దోషాः ఉక్తశ్చేత్. ఈ కేరళ వాళ్ళది భూత వైద్యం తంత్రాలు అంటారు, అది దేని కిందకి వస్తుందండి? ఇక్కడ భూత వైద్యాలు తంత్ర వైద్యాలు అది వైద్యం, అది వైద్యం, అది వదిలిపెట్టండి. ఇక్కడ ఏదైతే ఇప్పుడు
ఇక్కడ ఏదైతే చెప్పారో ఏది రాజసికులు తామసికులు తత్ర యజంతే సాత్వికా దేవాన్ ఇత్యుక్తం అత్ర యజంతే సాత్వికాః సాత్వికులు దేవతలను పూజిస్తారు అంటున్నారు. ఆ ప్రశ్న దేనికి సమాధానంగా చెప్పారు? అర్జునుడు ఎవరైతే శాస్త్రము తెలియకుండా శ్రద్ధను కలిగి ఉంటారో అన్నదానికి సమాధానంగా చెప్పారు. అక్కడ యజంతే సాత్వికాః దేవాన్ అన్నప్పుడు సాత్వికులు దేవతలను పూజిస్తారు అన్నప్పుడు అతను శాస్త్రాన్ని తెలిసినవాడా కాదా? ఏమండి, మళ్ళీ చెప్తున్నాను వినండి. అర్జునుడి ప్రశ్న ఏమిటి అంటే, సరే శాస్త్రాన్ని అనుసరించినటువంటి వాళ్ళకి ఎట్లాగూ ఏ గతి లేదు, శాస్త్రాన్ని అనుసరించకుండా తమ ఇష్టం వచ్చినట్లు చేసినటువంటి వాళ్ళు, ఎవరైతే శాస్త్రము తెలియదు కానీ శ్రద్ధ ఉన్నది వాళ్ళ పరిస్థితి ఏమిటి అన్న ప్రశ్నకు సమాధానంగా భగవంతుడు ఏమన్నాడు అంటే, సత్వాన్ని అనుసరించి వారి సత్వాన్ని అనుభవించి స్వరూపాన్ని అనుసరించి అందరికీ శ్రద్ధ ఉంటుంది. ఎందుకు? ఏ శ్రద్ధనైతే నువ్వు ఉంటుంది అన్నావో వారి స్వభావాన్ని అనుసరించి ఉంటుంది అని ఆ తర్వాత శ్లోకంలోనే 4వ శ్లోకంలో ఏమన్నారు? యజంతే సాత్వికాః దేవాన్ అన్నారు. సాత్వికులు దేవతలను పూజిస్తారు అని చెప్పేసి. ఇప్పుడు వారు శాస్త్రమును తెలిసి పూజిస్తున్నారా, తెలియకుండా పూజిస్తున్నవారా? నా ప్రశ్న అర్థమైందండి? తెలియకుండానే పూజిస్తున్నవాళ్ళు. శాస్త్రమును తెలియకుండా దేవతల్ని పూజిస్తున్నారు వాళ్ళు. శాస్త్రమును తెలియకుండా కూడా దేవతల్ని పూజిస్తున్నారు. ఎందుకంటే వాళ్ళ సత్వము సాత్వికము. శాస్త్రము తెలియకుండా దేవతల్ని పూజించే వాళ్ళు వాళ్ళ సత్వము సాత్వికమైతే, ఇప్పుడు మీరు మీరాబాయి ఉంది, మీరాబాయికి శాస్త్రం ఏమీ తెలియదు. చిన్నప్పుడు ఒక ఆయన వచ్చి ఒక శ్రీకృష్ణుడు బొమ్మ ఇచ్చాడు అంతే. ఆ బొమ్మని మళ్ళీ ఆయన తీసుకెళ్లేసరికి ఆమె ప్రాణం పోయినట్లు విలువెల్లాడిపోయింది. అది సాత్వికమైన శ్రద్ధ. ఆమెకు శాస్త్రం తెలియదు, శ్రద్ధ ఉంది కానీ సాత్వికము. కాబట్టి ఇక్కడ నేను ఇప్పుడు మీరు చెప్పినటువంటి కేరళ వైద్యానికి ఈ విషయం ఎందుకు చెప్తున్నాను అంటే, ఇక్కడ సాత్వికాః దేవాన్ యక్ష రక్షాంసి రాజసాహ రాజసికులు యక్షులను రాక్షసులను పూజిస్తారంటారు. ఈ రోజుల్లో మీకు తెలిసిన వాళ్ళు యక్షులను రాక్షసులను పూజించే వాళ్ళు ఎవరున్నారండి? కానీ ఇక్కడ పూజ అంటే పూజించబడేటువంటి వాడు కాదు, పూజా విధానమే. నేను ఇదే దేవతను రాజసిక ఉద్దేశంతో పూజించవచ్చు. ఇందాక వారు చెప్పినట్లుగా, ఆనంద్ కుమార్ గారు చెప్పినట్లుగా, నేను అదే భగవంతుణ్ణి మీరాబాయి కృష్ణుడిని ఎలా పూజించిందో, తుకారాం పాండురంగాన్ని ఎలా పూజించాడో అలా కాకుండా నేను ఒక ప్రయోజనం కోసం పూజిస్తే వాళ్లే యక్షరాక్షసులు అయ్యారు. ఇది నా అభిప్రాయం. యది మమ దోషోస్తి చేత్ జ్యేష్ఠః ఉచ్యంతాం కృపయా. తదర్థం అత్ర సర్వః అపి శ్లోకః అస్మాకం కృతే ఏవ ఉక్తః. తథైవ పునః ప్రేతాన్ భూతగణాశ్చాన్యే ఇత్యుక్తే అహం కేవలం మమ ప్రయోజనార్థమేవ తాన్న పూజయామి, అన్యేషాం ఉత్సాదనార్థమపి పూజయేయం. తథాపి స్యాత్. తర్హి తత్ర భగవంతం నేను భగవంతుణ్ణి ఒక సృష్టికి హాని కలిగించేటువంటి కారణం కోసం కూడా నేను పూజించవచ్చు. అంటే సృష్టికి హాని కలిగించడం అంటే, ఇప్పుడు నేనేదో లంచం తీసుకున్నాను, అదేదో పోలీస్ కేసు వచ్చింది, నన్ను రక్షించు అని చెప్పేసి నేను భగవంతుడిని ప్రార్థించేవాళ్ళు లేరా? అది రాజసికం అవుతుందా, తామసికం అవుతుందా? అదే వెంకటేశ్వర స్వామిని పూజించినప్పుడు వెంకటేశ్వర స్వామిని కాకుండా కేవలం ఏదో కేరళ భూత వైద్యుల్ని పూజిస్తేనే రాజసికులు తామసికులు గారండి. వెంకటేశ్వర స్వామిని కూడా నా పాపాన్ని రక్షించుకోవడానికి పూజిస్తే నేను తామసికుణ్ణే అవుతాను. ఇది ఏవం తత్ర అవగంతవ్యః ఇతి భాతి. తత్ర జ్యేష్ఠాः కృపయా తత్ర దోషోస్తి చేత్ కృపయా వదంతు ఇతి ప్రార్థయే. ఇతోపి అధికం సమయం స్వీకృతం మయా. మహోదయ, ఒక్క క్లారిఫికేషన్. అంటే ఇప్పుడు ఇష్టకామేష్టి యాగాలు అని చేస్తుంటారు, అంటే ఏదో ఒకటి ఆశించి, మరి దానికి ఇప్పుడు మీరు చెప్పిన దానికి తేడా ఉందా? అది ఇది రెండు. అందుకనే ఇక్కడ ఏమిటి అంటే అండి, ఇక్కడ ధర్మశాస్త్రం వేరు, అధ్యాత్మ శాస్త్రం వేరు. ధర్మశాస్త్రం మన దగ్గర నిషిద్ధమేమీ కాదు. ధర్మ అర్థ కామ మోక్షాల్లో మోక్షము అనేటువంటి శాస్త్రం కోసం చెప్పినటువంటి శాస్త్రం అది అపవర్గానికి సంబంధించినది. అర్థకామాలకు సంబంధించి అర్థకామాలు మన దగ్గర ఉండడమే తప్పు, వాటిని సంపాదించడమే తప్పు, వాటిని కోరుకోవడమే తప్పు అనేటువంటిది అందరి కోసము ఉన్నటువంటి సందేశం కాదు. ఆ సందేశము ఒక రకము వాళ్ళకి,
వాళ్ళు ఏదైతే అర్థకామాల్ని కోరుకుంటున్నారో చతుర్విధ పురుషార్థాల్లో వాటిని ధార్మికంగా సంపాదించుకుంటే చాలు. సత్యం వద ధర్మం చెర. అందరూ మోక్షాన్ని పొందాలి. ఎలాగో మోక్షాన్ని పొందే వరకు మనకి నిష్కృతి లేదు. అలాగని కేవలము ధార్మికంగా ఏదన్నా సంపాదించుకుంటే కూడా దానిలో తప్పు అనేటువంటిది కాదు. అధ్యాత్మ శాస్త్ర రీత్యా అది బంధం అవుతుంది, బంధనకారకం అవుతుంది. అటువంటి సందేశాలు మనకి భగవద్గీతలో ఉంటాయి. ఎందుకంటే భగవద్గీత ప్రధానంగా అక్కడ ముఖ్య గౌణమే. భగవద్గీతను పర్సనాలిటీ డెవలప్మెంట్ గురించి చెప్పేవాళ్ళు కూడా ఉన్నారు. అటువంటి అంశాలు కూడా అందులో ఉండవచ్చు. కానీ అది ప్రధానంగా బ్రహ్మ విద్య, యోగ శాస్త్రము, గౌణముగా ధర్మశాస్త్రము. కాబట్టి ఒక మెసేజ్ని ఇంకో మెసేజ్ తోటి మనము కన్ఫ్యూజ్ కాకూడదు. ధర్మానికి మన శాస్త్రాలు ఎప్పుడు కూడా వ్యతిరేకము కాదు. అర్థకామాలను ధార్మికంగా సంపాదించుకోవాలని మాత్రమే చెబుతున్నాయి. అధార్మికంగా చేయకూడదు అనేటువంటిది. ఎందుకు అంటే అది పతనానికి కారణమవుతుంది. అలా ధార్మికంగా చేయడంలో అతనికి ఒక నిగ్రహం అలవాటు అవుతుంది. ఆ తర్వాత ఆధ్యాత్మిక జ్ఞానాన్ని గ్రహించేటువంటి యోగ్యత వస్తుంది అని చెప్పేసి ఏవం తత్ర అస్మాభిర్ అవగంతవ్యం ఇది భాతి. అత్రాపి పునః జ్యేష్ఠైః ఏవ వక్తవ్యం తథా. తదర్థం అత్ర అక్కడ యథా భగవతా వ్యాసేన ఉచ్యతే దుర్జనః సజ్జనో భూయాత్ సజ్జనః శాంతిమాప్నుయాత్ శాంతో ముచ్యేత బంధేభ్యః. ప్రథమం తు దుర్జనః సజ్జనః భూయాత్ సజ్జనః శాంతిమాప్నుయాత్. ఆరురుక్షోర్మునేర్ యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ యోగారూఢస్య శమః కారణముచ్యతే. తత్ర ఏకస్య కృతే కదాచిత్ కర్మ కారణం భవతి, కదాచిత్ కర్మణః శమః కారణం భవతి. తదర్థం తదేవ యదుదాహరణం పూర్వం ఉక్తం తత్ర ఔషధాని బహూని సంతి పరం మహ్యం కిమౌషధం అపేక్షితం ఇతి జ్ఞానం తత్ర అస్మాభిః జాగరూకైః తత్ర అవగంతవ్యం ఇతి భాతి. భవతు. ధన్యవాదాలు. ఇప్పుడు చెప్పండి, ఇంతకీ ఇప్పుడు యజ్ఞం ఎవరైతే చేస్తున్నారో దశరథుడు చేసినటువంటి యజ్ఞం తప్పంటారా, రైట్ అంటారా? రైట్. దశరథుడు యజ్ఞం చేయకపోతే మనకు శ్రీరాముడు లేడు. దశరథుడు చనిపోతే చనిపోయి ఉండొచ్చు. ఈ జగత్తుకి శ్రీరాముడు ఉండేవాడు కాదు. తదర్థం తత్ లోక కళ్యాణార్థం కృతం. తదర్థం అంటే ఆపాతతః మనకు ఏదైతే కనిపిస్తుందో అది మాత్రమే మనము ఎప్పుడు కూడా భావించకూడదు. అక్కడ శాస్త్రం అనేటువంటిది అంత తేలికగా బైబిల్ ఖురాన్ లాగా జస్ట్ అందరికీ ఒకటే మందు, అందరూ ఇదే పాటించాలి లేకపోతే చచ్చిపోవాలనేటువంటిది కానే కాదు. అధికారి భేదమే మన దగ్గర వైశిష్ట్యము. కాబట్టి అధికారి భేదము అంటే అది ఒకప్పుడు వ్యవస్థ చాలా సమగ్రంగా ఉండేది. ఇప్పుడు ఆ బాధ్యత అంతా ఆయా అధికారుల మీదనే పడింది. ఎలాగైతే మనకి రోగం వచ్చింది చెప్పడానికి ఇప్పుడు డాక్టర్లు ఉన్నారో, ఈ విషయంలో సమస్య ఏమిటి? మన రోగం ఏంటో ఎవరు తెలుసుకోవాలి? అజ్ఞానం అనే రోగం గురువుల దగ్గరికి వెళ్ళాలండి. ఇక్కడ గురువులు అంటే మళ్ళీ గురువులు అంటే డౌట్. కాబట్టి ఇవన్నీ వ్యవస్థ క్లిష్ట విద్యతే ఇది కారణేన మొత్తానికి ఏదైనా కూడా ఔషధం అనేటువంటిది అస్మాకం రోగం అనుసృత్య భవతి ఇత్యేవ ఉద్దేశः. తావదేవ. తదనుసృత్య భిన్నాः సందేశాः అత్ర భగవద్గీతాయాం సంతి ఇతి కారణేన అస్మాభిः శ్రద్ధాలుభిः భూత్వా తస్య అధ్యయనం కరణీయం ఇత్యేవ తత్ర మయాపి తథా కర్తుం భగవాన్ యోగ్యతాం దద్యాత్ ఇతి ప్రార్థయిత్వా అహం విరమామి. ధన్యవాదాలు. మధురంగా చెప్పారు. మధురంగానా, కఠినంగా చెప్పలేదా? లేదు, చాలా భవతు. తర్హి నా ఫోటో వేసినందుకు ఆ వెల్త్ కూడా తీరిపోయింది. కాబట్టి మళ్ళీ ఫోటో వేశారు, మళ్ళీ నన్ను మాట్లాడలేదు అని నేను బాధపడకుండా తర్హి తదపి భవతు అత్యంతం. తర్హి కార్యక్రమः अत्र एकेपि दोषाः सन्ति. अत्र अपरः विषयः अस्ति. यद्यपि अद्य विरमामि इति एतत् तृतीयं वारं वा किमपि वदामि, ज्येष्ठाः सन्ति चेत् अत्र एकं सौकर्यं भवति. यद्यपि सर्वेषां पुरतः ते न वदन्ति, यदि मया दोषः उक्तश्चेत् आचार्यैः
तत्र किमपि वक्तव्यं चेत् सर्वेषां पुरतः वदामि चेत् तत्र किञ्चित् अन्यथा चिन्तयेत् इति मत्वा परं मह्यं तु ते वदेयुः, तेषां कृपा मह्यं तादृशी विद्यते इत्येव अहं चिन्तयामि। तत् प्रयोजनं विद्यते, नो चेत् तत्र कदा तादृशः अवसरः लभ्येत तर्हि तदर्थमेव अहं धैर्येण वदामि। मम मनसि यद्यदागतं तद् मया अवगतं, तत्र कः मम दोषः? కాబట్టి మనం పెద్దల ముందు చెప్తే అదొక సౌకర్యం అన్నమాట అండి. మనల్ని సరిచేసేటువంటి అవకాశం వాళ్ళు పెద్దలు మన మీద అనుగ్రహంతో వారు కల్పిస్తారు. తదర్థం తత్ర యద్యపి మమ దోషాः सन्ति चेदपि ఆచార్యాः మాం పరిష్కుర్యుः ఇత్యేవ ప్రార్థయామి. భవతు. ధన్యవాదాలు. ధన్యవాదాలు. समाप्यते किं महोदय? अग्रिमः कार्यक्रमः काप्रेवर्य महोदय आज्ञां ददाति चेत् समापयामः. नरेन्द्र काप्रेवर्यः नमस्कारः, समापनं कुर्मः वा? अस्तु. अस्तु महोदय, समापनं कुर्मः. भवानेव शान्तिमन्त्रं पाठयन्तु. कः मन्त्रः पठ्यते महोदय अनुदिनं? सर्वे भवन्तु सुखिनः. ओम सर्वे भवन्तु सुखिनः. ओम सर्वे भवन्तु सुखिनः. सर्वे सन्तु निरामयाः. सर्वे सन्तु निरामयाः. सर्वे भद्राणि पश्यन्तु. सर्वे भद्राणि पश्यन्तु. मा कश्चित् दुःखभाग् भवेत्. मा कश्चित् दुःखभाग् भवेत्. ओम शान्ति शान्ति शान्तिः. ओम शान्ति शान्ति शान्तिः. ధన్యవాదాలు. ధన్యవాదాలు మహోదయ, నమస్కారం. ధన్యవాదాలు అమరేంద్ర మహోదయ, ధన్యవాదాలు. ధన్యవాదాలు. ధన్యవాదాలు సంస్కృతి భారతి తెలంగాణ.